श्रीतुलसीस्तोत्रम् जगद्धात्री नमस्तुभ्यं विष्णोश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः नमस्तुलसी नमस्तुलसीकल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदेवि नमः सम्पत्प्रदायिके पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्रयतिमानवं मानवं मामि शिरसा देवीं तुलसीं विलसत्तनु यां दृष्ट्वा पापिनो मर्त्या मुच्यन्ते सर्वकिल्विषात् तुलसया रक्षितं सर्वं जगदेत्तच्चराचरं या विनिहन्ति पापानि दृष्ट्वा वा पापीभिर्नरेः नमस्तुलस्यतरां यस्येवञ्जलिं कलो। कलयन्ति सुखं सर्वं स्त्रियो वेश्यास्तथा परे तुलस्यानापरं किञ्चित् देवतं जगतीतले यथा पवित्रितो लोको विष्णुसङ्गेन वैष्णवः तुलस्याः पल्लवं विष्णो शिरस्यारोपितं खलु आरोपयति सर्वाणि श्रेयांसी वरमस्तके तुलस्यां सकला देवा वसन्ति सततं यतः अतस्तामर्चयेल्लोक सर्वान् देवान् समर्चयन् नमस्तुलसी सर्वज्ञे पुरुषोत्तम वल्लभे पाहि मां सर्व पापेभ्यः सर्व संपत् इति स्तोत्रं पुरा गीतम् पुण्डरीकेन धीमता विष्णुमर्चयता नित्यं तुलसी तुलसी श्रीर विद्या तुलसीश्रीर्महालक्ष्मीर्विद्याविद्यायिशस्विनी धर्म्या धर्मानना देवी देवी देवमनः प्रिया प्रिय सखी देवी द्योर्भूमिर्चलाचला षोडशेतानि चला। नामानि तुलस्याः कीर्तियन्नरः लभते सुदरां विष्णु विष्णुपदं लभेत् तुलसी भूर्महालक्ष्मीः प्रिया, तुलसी पद्मिनीश्रीहरिप्रिया शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते मनः कृतं तुलसी तुलसीस्तोत्रं सम्पूर्णम्